ॐ नमो भगवते वासुदेवाय। तृतीयस्कन्धः अथ दशमोऽध्यायः। विदुर उवाच अन्तर्हिते भगवति ब्रह्मालोकपितामहः प्रजाससर्जकदिदा दैहिकीर्मानसीर्विभुः ये च मे भगवन् पृष्टा त्वय्यर्था बहुवित्तमा तान् वदस्वानुपूर्व्येण चिन्तिन्न सर्वसंशयान्। सूत उवाच एवं संचोदितस्तेन क्षत्रा कौशारवो मुनिः प्रीतप्रत्याहतान् प्रश्नान् हृदि स्थानद भार्गव। मैत्रेय उवाच विरिञ्चोऽपि तदा चक्रे दिव्यं वर्षशतं तपकाम् आत्मन्यात्मानमावेश्य यदाह भगवानजः तद्विलोक्याब्जसम्भूतो वायुना यदधिष्ठितः पद्मबम्बश्च तत्काल कृतवीर्येण कम्बिदं तपसा खेदमानेन विद्यया चात्मसंस्थया विवृद्धविज्ञानबलो न्यपाद्वायुं सहाम्बसा तद्विलोक्य वियद्वापि पुष्करं यदधिष्ठितम् अनेन लोकान् प्राक्लीनान् कल्पितास्मीत्य चिन्तयत् पद्मकोशं तदाविश्य भगवत्कर्म चोदितः एकं व्यभाक्षी दुरुधा त्रिधा भाव्यं द्विसप्तदा एतावान् जीवलोकस्य संस्थाभेदसमाहृतः धर्मस्य ह्यनिमित्यस्य विपाकः परमेष्ट्यसौ। विदुर उवाच यदाथ बहुरूपस्य हरेरद्भुतकर्मणः कालाख्यं लक्षणं ब्रह्मन् यथा वर्णयन प्रभो। मैत्रेय उवाच गुणव्यधिकराकारो निर्विशेषो प्रतिष्ठितः पुरुषस्तदुपादानम् आत्मानं लीलया सृजत् विश्वं वै ब्रह्म तन्मात्रं संस्थितं विष्णुमायया ईश्वरेण परिच्छिन्नं कालेनाव्यक्तमूर्तिना यथेनादीन् तदाग्रे च पश्चादप्येदधीदृशं सर्गो नवनिर्विधस्तस्य प्राकृतो वैकृतस्तु यः कालद्रव्यगुणैरस्य त्रिविध प्रतिसङ्क्रमः आद्यस्तु महतः सर्गो गुणवैषम्यमात्मनः द्वितीयस्त्वहमो यत्र द्रव्यज्ञानक्रियोदयः भूतसर्गस्त्रियीयस्तु तन्मात्रो द्रव्यशक्तिमान् चतुर्थ ऐन्द्रियः सर्गो यस्तु ज्ञानक्रियात्मकः वैकारिको देवसर्गः पञ्चमो यन्मयं मनः षष्ठस्तु तमः सर्गो यस्त्वद्बुधिकृतप्रभो षडिमे प्राकृता सर्गा वैकृतानपि मे शृणु रजो भाजो भगवतो लीलेयं हरिमेधसः सप्तमो मुख्यसर्गस्तु षड्विधस्तस्तुषां च यः वनस्तपस्योषशिलत्तात्वक् सारावीरुधो द्रुमाः उस्तोत्रः ससस्तमप्राय अन्धस्पर्शावशेषिणः तिरश्चामष्टमः सर्ग सोष्टाविशं द्विदो मदक अविदो भूरितमसो क्राणज्ञाह्यद्यवैदिनः गौरजो महिषः कृष्ण सूकरो गवयो गुरुरुः द्विषफा पशवैश्चेमे अविरुष्ट्रश्च सत्तम खरोश्वोश्वतरो शौरं शरभश्च मरीतदा एते चैकशता शक्त शृणु पञ्जनकान् पशून् श्वासृगालो वृको व्याक्रो मार्जारशशगल्लकौ सिंहः कपिर्जग कूर्मो गोधा च मकरादयः कङ्गकृद्रवडश्येन भासभल्लूकबर्हिणः हंससारसचक्राह्व काकोलूदकादयगकाः अर्वाक्स्तोतस्तु नवमः क्षत्तरेगविधो नृणां रजोदिगा कर्मपरा दुःखे च सुखमानिनः वैकृतास्तरय एवैते देवसर्गश्च सत्तमा वैकारिकस्तु यः प्रोक्तः कौमारस्तु भयात्मकः
देवसर्गश्चाष्टविधो विबुधा पितरोऽसुराः गन्धर्वाप्सरः सद्दो यक्षरक्षांसि चारणाः भूतप्रेतपिशाचाश्च विद्याध्रा किन्नरादयः दशैते विदुराख्यादा सर्गास्ते विश्वसृक्कृताः अध परं प्रवक्ष्यामि वंशामन्वन्तराणि च एवं रजप्लुतस्रष्टा कल्पादिष्वात्मभूर्हरिः सृज्यत्यमोघसङ्कल्प आत्मैवात्मानमात्मना इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां तृतीयस्कन्धे दशमोऽध्यायः सर्वत्र गोविन्दनामसङ्कीर्तनं गोविन्द गोविन्द नारायण अखिलगुरो भगवन्नमस्ते।